वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं डाक्टर एस.टी.के. रङ्गाचार्युलु आन्ध्रदेशे राजमहेन्द्रनगरे संस्कृतकलाशालायां प्राचार्यपदवीं निरूक्ष्य ततः इदानीं निवृत्तोऽस्मि। अद्य तावत् सर्वतन्त्रस्वतन्त्रस्य भट्टोजीदीक्षितस्य वैयाकरणमतोन्मज्जननामककारिकाग्रन्थस्य व्याख्यानभूते कौण्डभट्टविरचिते भूषणसारग्रन्थे कतिपयान् मुख्यांशान् इदानीं प्रस्तौमि। तत्र आदौ प्रत्ययानां प्रकृत्यर्थानुस्वार्थबोधकत्वम् एवं नियमः दार्शनिकैरङ्गीकृतः। चित्रगुवानया इत्यादौ कमानया इत्याकाङ्क्षायाम् आनयनक्रियानिरूपितकर्मत्वं प्रकृत्यर्थे अन्वयति। अतः तादृश नियमस्य स्वरूपम् एवं नामार्थप्रकारकबोधे कार्यकारणभावः कथं वा वर्तते, तादृशकार्यकारणभावस्य आवश्यकत्वम् अस्ति वा न वा इत्येवं विचारः। अनन्तरं मीमांसाशास्त्रे वषट्कर्तृप्रथमपक्षः इति श्रुतिर्वर्तते। तदधिकरणस्य विचारः। विशिष्टशक्तिवादे तदधिकरणविरोधः वर्तते वा न वा इत्येवं विचारः। एवमेव मीमांसाशास्त्रे एव त्यङ्गैः स्विष्टकृतं युज्यते इत्यत्र त्यङ्गैः इत्यत्र समासः विशिष्टशक्तिस्वीकारे एव सङ्गच्छते, न तु विपेक्षावादे लक्षणादिना इत्यंशान् अद्य प्रस्तौमि। प्रथमतः प्रत्ययानां प्रकृत्यर्थानुस्वार्थबोधकत्वम्। चित्राः गावः इषिसः चित्रगुः तम् आनय चित्रगुमानय इत्येवं वाक्ये आनयनक्रियाजन्यकर्मत्वं चित्रगुरित्यस्य। समासादौ विशिष्टशक्त्यङ्गीकारे प्रत्ययानां प्रकृत्यर्थानुस्वार्थबोधकत्वमिति व्युत्पत्त्या प्रकृत्यर्थे कर्मत्वाद्यन्वयापत्तिः। पुनः कर्मत्वाद्यनन्वयापत्तिः। यतो हि विशिष्टोत्तरमेव प्रत्ययोत्पत्तेः विशिष्टस्यैव प्रकृतित्वात्। प्रत्ययविधान अवधित्वरूपप्रकृतित्वस्य समासे एव सत्वेन तादृश अवधित्वरूपप्रकृतित्वम् उत्तरपदे असत्वेन तत्र लक्षणायां प्रत्ययार्थ अनन्वयापत्तिः। यद्यपि सन्निहितपदार्थगतस्वार्थबोधकत्वमिति व्युत्पत्तिं कल्पयामः, यतो हि व्युत्पत्तीनाम् अनुभवविरोधितया समासव्याससाधारण्येन प्रकृतिपदपरित्यागेन सन्निहितपदार्थगतस्वार्थबोधकतयैव कल्पनं योक्तुम्। अतः विशिष्टे शक्तिकल्पनापेक्षया व्युत्पत्तिविपर्ययकल्पनैव ज्यायसी इति यदुक्तं तदपि अयुक्तमेव। कुम्भस्य समीपम् उपकुम्भं पिप्पल्याः अर्धौ अर्धपिप्पली इत्यादौ
पूर्वपदार्थे विभक्त्यर्थान्वयेन तस्याः व्युत्पत्तेः व्यभिचारात्। यद्यपि उपकुम्भमित्यादौ सन्निहितपदार्थकथेतु व्युत्पत्तौ सन्निहितं नाम सन्निधानमेव आनुशासनिकसन्निधेः विवक्षितत्वात्। तथा च यत्पदोत्तरं या विभक्तिरनुशिष्टा सा तदर्थगतं स्वार्थं बोधयति। समासे तावतु समस्यमानपदोत्तरमेव अनुशासनम्। यथा समभिव्याहृतपदानामेव वाक्यत्वं न तु पदसमभिव्याहारस्य। तथा समभिव्याहृतपदानामेव समासत्वं न तु पदसमभिव्याहारस्य इति समासात् प्रत्ययानुशासनस्य समस्यमानपदेभ्य एव अनुशासने पर्यवसन्नतया समासघटकपदानाम् आनुशासनिकप्रत्यय सान्निध्यस्य अनपायात् उपकुम्भादौ उपपदार्थान्वितस्वार्थबोधकत्वं प्रत्ययस्य अक्षतमेवेति वक्तुं शक्यते। तथापि अर्धवत्सूत्रेण विशिष्टस्यैव प्रातिपदिकसंज्ञाविधानात् विशिष्टोत्तरमेव विभक्तेरनुशिष्टतया विशिष्टस्यैव विभक्तिसान्निध्यमिति उपकुम्भमित्यादौ उपादीनाम् आनुशासनिक विभक्तिसान्निध्याभावात् उक्तव्यप्ततेः व्यभिचार एव। किंच समस्यमानपदानामपि प्रातिपदिकत्वे तु प्रत्येकं सुभापत्तिर्दोषः। तादृशसुपः प्रातिपदिक अनवयवत्वात् न सुभृगपि सिद्ध्यति। तर्हि सुबोधात् प्रातिपदिको इति शास्त्रम् अनर्थकं स्यात्। अतः सन्निहित इत्यस्य न सन्निधानम् इत्यर्थः। तादृश अर्थः अयुक्त एव। अपि च प्रत्ययानं प्रकृत्यर्थान्विते इत्यस्य प्रकृतित्व आश्रयार्थे इत्यर्थः। स्वरूपसम्बन्धेन अवयवानामपि प्रकृतित्व आश्रयार्थत्वम् अक्षतमेव। अतः तदन्वित स्वार्थबोधकत्वं प्रत्ययानां निराबाधमेव इत्यपि वक्तुं नैव शक्यते। यतोहि पंकजमानया दण्डिनं पश्य शूलिनं पूजय इत्यादौ पंकदण्डशूलेषु आनयन दर्शन पूजनादेः अन्वय प्रसंगात् तत्र पंकजशब्दस्य योगरूढत्वेपि स्वरूपसम्बन्धेन प्रकृतित्वस्य पंकजशब्दे सत्त्वेन तदर्थान्वितस्वार्थबोधकत्वस्य अम्प्रत्ययस्य आपत्तौ तस्यैव आनयनक्रियायाम् अन्वयापत्तिः। अघटान् आनय इत्यत्र घटेपि आनयन अन्वयापत्तिश्च। अतः प्रत्यक्प्राग्वर्ति पदजन्य उपस्थिति विशेष्यत्वं प्रकृत्यर्थत्वम्। अतः दण्डिनमानया इत्यादौ
दण्डादौ न विभक्त्यर्थान्वयः परन्तु गाम् आनयति कृष्णः दण्डेन इति वाक्ये कृष्णः कृष्णे तृतीयार्धान्वय प्रसंगापत्तिः तत्रापि अवयवधानांशनिवेशे तु उपगममित्यादौ दोषः तदवस्थैव यदि समस्यमानपदार्थकता स्वार्थबोधकत्वं समासोत्तरविभक्तेः कल्प्यते तत्र योग्यताधिकमेव नियामकं भवितुमर्हति तथापि अक्लुप्तव्युत्पत्तिकल्पना क्लुप्तव्युत्पत्तित्यागञ्च अपेक्ष्य समुदायशक्तिकल्पनस्यैव युक्तत्वात् एवं नामार्थप्रकारकबोधे विशेष्यतया विभक्तिजन्योपस्थितिर्हेतुः इत्येष नियमः वर्तते राजपुरुषेत्यादौ विना विशिष्टशक्तिं राजाधिपते तत्सम्बन्ध्यादौ लक्षणास्वीकारे नामार्थप्रकारकबोधे विशेषतया विभक्तिजन्योपस्थितिर्हेतुरिति व्युत्पत्तेः पुरुषादेः विभक्तिजन्य उपस्थितिविषयत्वाभावात् राजसम्बन्धिरूपनामार्थस्य पुरुषे अनन्यापत्तिः लक्षणावादिमते चित्रगुरित्यादावपि चित्रपदेन अथवा गोपदेन वा लक्षणया चित्राभिन्न गोस्वामी लक्ष्यते इत्युक्तौ पदार्थयोः पृथग् अनुपस्थित्या अन्वयप्रसक्तिरेव नास्ति इति दोषः प्रसज्यते एव लक्षणावादिमते नीलोत्पलमित्यादौ कर्मधारये न शक्तिः न वा लक्षणा किन्तु पदाभ्यां पदार्थयोः अभेदस्य च संसर्गतया लाभेन नीलाभिन्नौ उत्पलौ इति बोधोदये अत्रापि उत्तरपदे लक्षणायाः आश्रितत्वात् तदा अन्वयप्रसक्तिरेव नास्ति न स्यात् किञ्च रक्षणाश्रयणे तण्डुलपचति इत्यादौ कर्मत्वादिसंसर्गेण तण्डुलादेः पाकादौ अन्वयवारणाय प्रातिपदिकार्थप्रकारकबोधं प्रति विभक्तिजन्योपस्थितिर्हेतुतया तादृशकार्यकारणभावस्य आवश्यकतया पुरुषादेः विभक्तिजन्य उपस्थितिविषयत्वाभावात् व्युत्पत्तिभङ्गः दुर्वारेव लक्षणावादे एवं तण्डुलः शुभ्रः इत्यादौ प्रातिपदिकार्थक प्रथमार्थे तण्डुलादेः तस्य च शुक्ले अभेदेन अन्वयः किञ्च प्रातिपदिकार्थप्रकारकबोधं प्रति विभक्तिजन्योपस्थितिर्हेतुरिति कार्यकारणभावस्य समासातिरिक्तविषयकतया संकोचे विशिष्टे शक्तिस्वीकारं परित्यज्य लक्षणाश्रयणं युक्तमेव इति चेत् वृत्तिविक्रयो समानार्थकत्वनियमभङ्गापत्तिः यतो हि राज्ञपुरुषः राजपुरुषः इत्यत्र राजन् शब्दस्य सम्बन्धिनिलक्षणायां वृत्तौ राजसम्बन्ध्यभिन्नपुरुषः इति बोधोदयात् राजपुरुषेति विग्रहवाक्यात् राजसम्बन्धवान् इति बोधोदयेन वृत्तिविक्रयो समानार्थकत्वभङ्गापत्तिः तत्र हि शक्तिग्राहकेषु विवरणस्य गणनस्य असाङ्गत्यापत्तेः सम्बन्धमात्रे लक्षणास्वीकारे तु
राजसम्बन्धपुरुषः इत्येव बोधः सिद्ध्येत्। तथा सति पुरुषपदोत्तर श्रूयमाण प्रथमा विभक्तिराहित्यस्य राजपदे सत्वात् अभेदबोधो दुर्वार एव। तस्मात् लक्षणास्वीकारे बहुव्युत्पत्तिभङ्गः स्यादिति वैयाकरणैः समासादिवृत्तौ विशिष्टशक्तिः आदृता। अयमत्र विशेषः। विशिष्टशक्तिस्वीकारे मीमांसाशास्त्रं शब्दशास्त्रस्य अनुकूलमेव, न तु प्रतिकूलम्। मीमांसकानाम् आश्रयः प्रतिकूलः। तदेव ग्रन्थारम्भे कौण्डभट्टेन गौतमजेमिनीयवचनः तद्व्याख्यातृभिर्दूषितान् सिद्धान्तान् अपपत्ति विप्रकटये तेषां वचो दोषये इत्युक्तम्। भगवान् जेमिनिः अस्मन्मतस्य अनुकूल एव। भगवान् गौतमः अस्मन्मतस्य अनुकूल एव। तद्व्याख्यातारः प्रतिकूला एव। कथमिति चेत् विशिष्टशक्तिस्वीकारादेव वषट्कर्तुप्रथमपक्षः इत्यत्र वषट्कर्तुः भक्षणं प्राथम्यविशिष्टमिति भगवतः जेमिनेः सिद्धान्तः। सस्यसिद्धान्तः विशिष्टशक्तिवादे उपपद्यते एव। सोमयागप्रकरणे वषट्कर्तुप्रथमपक्षः इति श्रूयते। तत्र भक्षान्तरविधानं वा उत होतृचमसीति समाख्याप्राप्तभक्षानुवादेन प्राथम्यविधिः। ततश्च समाख्यया यत्र वषट्कर्तुः भक्षणं प्राप्तं तत्र प्रथमं कर्तव्यं, ततो अन्यस्य भक्षणं कर्तव्यमिति तद्वाक्यार्थः। वषडिति देवतोद्देशेन हविस्त्यागसम्बन्धी मन्त्रविशेषः। तं करोति इति वषट्कर्ता। वषण्नामकमन्त्रोच्चारयिता होतृविशेषः इत्यर्थः। यत्र तु ग्रहेषु चमसान्तरेषु वा न समाख्यया भक्षणप्राप्तिः तत्र सत्यपि वषट्कारे होत्रादेः नास्ति भक्षणं यथा ग्रामस्तुतः। अतः लाघवात् समाख्याप्राप्तभक्षानुवादेन प्राथम्यविधिरिति पूर्वपक्षे भगवता जेमिनि महर्षिणा एवं सिद्धान्तितं वषट्कारश्च भक्षयेत् इति। तेषामयं भावः। भक्षानुवादेन प्राथम्यविधाने उद्देश्यस्य प्रथमप्रतीत्यवश्यं भावात् भक्षशब्देन तदर्थः प्रथमो प्रतिपाद्यः। पश्चात् प्रथमशब्देन तदर्थप्रतिपाद्यः न एतत् सम्भवति, न च एतत् सम्भवति। यतोहि उद्देश्यविधेयभावेन अन्वये पदार्थानां पृथगुपस्थितिरेव तन्त्रं। समासे पदार्थानां पृथग् अनुपस्थित्या विशिष्टस्य अर्थवत्वात् न तत्र उद्देश्यविधेयभावेन अन्वयः सम्भवति। अन्यथा पदद्वयस्यापि युगपदेव विशिष्ट एकार्थप्रतिपादकत्वाभावे विशिष्टोपस्थितिजनकत्वरूपैकार्थीभावलक्षण सामर्थ्याभावेन प्रथमभक्षः इति समासस्यैव अनुपपत्तेः। तथा च प्रकृते प्राथम्यस्य पूर्वकर्मणि अनिवेशेन वषट्कर्तृप्राथम्य उभयविशिष्टं भक्षान्तरमेव
सोमसंस्कारार्थं विधीयते। तत्र च योगार्धत्वेन वषट्कारस्य क्लुप्तत्वात् कर्तृरूपलक्षणमात्रेण अर्थातु निमित्तत्वावगतेः वषट्कारनिमित्तकमिदं भक्षणं गृहेषु चमसेषु वा अविशेषात् सिद्ध्यत्येव। एवञ्च ग्रावस्तुतोऽपि भक्षणम् अस्त्येवेति। एवञ्च उद्देश्यविधेयभावेन अन्वये विशिष्ट एकोपि स्थितिजनकत्वरूप एकार्धीभावलक्षण सामर्थ्याभावात् प्रथमपक्षे समासः न सिद्ध्यति इति कृत्वा वषट्कर्तुः भक्षणं प्राथम्य विशिष्टम् इति एतदधिकरणे मीमांसकैः सिद्धान्तितम्। अयं च सिद्धान्तः वैयाकरणोक्तरीत्या कर्मधारयेपि विशिष्टस्वीकारादेव सङ्गच्छते। एतत् सर्वं तृतीयाध्याये प्रथमपादे दशमाधिकरणे भक्षमुद्दिश्य प्राथम्यविधानं युक्तम् एकप्रसरत्वभङ्गापत्तेः इत्यादिना स्पष्टीकृतमेव। एवञ्च पदार्थयोः उद्देश्यविधेयभावेन अन्वये पृथगुपस्थितिः तन्त्रमिति व्युत्पत्तिः। विशिष्टशक्त्यनङ्गीकारे तु तद्भङ्गापत्तिः दुर्वारा च त्र्यङ्गैः स्पष्टकृतं यजति। अत्र त्रित्वविधानं विशिष्टशक्तिस्वीकारादेव उपपद्यते। यतो हि मीमांसाशास्त्रे दशमाध्याये सप्तमे पादे द्वितीयाधिकरणे त्र्यङ्गैः स्पष्टकृतं यजति इति अंगानुवादेन तत्त्वविधानं वर्तते। पशौ चोदकप्राप्तः शिष्टकृद्यागः प्रधानहविर्भ्यः हृदयादिभ्यः उत्तरार्धं गृहीत्वा कर्तव्यः उत अंगान्तरेभ्यः इति संशये प्रधानशेषप्रतिपत्त्यर्थत्वात् प्रकृतौ पश्यावपि प्रधानशेषेभ्यः कर्तव्यः इत्युक्तम्। त्र्यङ्गैरिति वचनं तु त्रित्वविशिष्ट अंगानामेव विधायकं। तत्र च इज्याविशेषाणाम् अंगानां प्राप्तत्वात् प्राप्तविवेकेन त्रित्वविधौ पर्यवसानो स्यात्। तेन तेषामेव अंगानां मध्ये त्रिभिरङ्गैः स्पष्टगुदिज्येतेति पूर्वपक्षे प्रथमपक्षः इत्यत्रैव त्र्यङ्गैरिति समास अनुपपत्य अंगानुवादेन त्रित्वन्न विधीयते, किन्तु त्रित्वविशिष्ट अंगान्तरविधानमेतत्। तथा च इज्याशेषभूत हृदयातिरिक्तैः त्रिभिरङ्गैः स्पष्टगुदिज्येत इति जैमिनीये सिद्धान्तितम्। तदेव उक्तं त्रित्वं न अंगानुवादेन विधातुं शक्यते, तथा तस्य प्रसरभेदेन सामर्थ्यं हि विहन्यते इत्यादिना। कल्पसूत्रे हृदयादि एकादशाङ्गानि एवं स्पष्टीकृतानि। हृदयं वक्षः उरक्णौ उभे पार्श्वे गुदं जिह्वा यकृत् सव्यन्दोः दक्षिणाश्रोणिः। अत्र यकृत् नाम क्लोम्नः द्वितीयम् आत्मानं करोति इति यकृत्। इति नैघण्टिकवचनात् कुक्षौ दक्षिणभागीय कृष्णवर्म मांसखण्डविशेषः यकृच्छब्देन अभिधीयते। अत्र
त्रीण्यङ्गानि दक्षिणहांसः सव्याश्रुणिः गोदं तृतीयम् अंशो नाम दक्षिणभुजस्य शिरोभागः यद्यपि गोदस्य इत्याशेषत्वम् अस्ति तथापि तन्मध्यभागस्य स्विष्टकृतदेशः प्राप्यते अपि तु गोदतृतीयोत्तरार्धस्यैवेति तत्रापि संस्कारान्तरता तथा च स्विष्टकृद्धोमाधिकरणे जैमिनेः सूत्रौ इज्याशेषात् स्विष्टकृदिज्येत प्रकृतिवत् त्र्यङ्गैर्वा शरवद्विकारः स्यात् इति अत्र त्र्यङ्गैरिति द्विसमासविषये विशिष्टशक्त्यनङ्गीकारे एकप्रसरदाभङ्गः स्यात् नाम समासाद्धि उद्देश्यविधेयभावरहितेनैव पदार्थोपस्थितिर्भवति स्वभावात् भक्षमुद्दिश्य प्राप्तस्य विधाने तु तद्भङ्गः स्यात् प्रथमम् उद्देश्य प्रतीतौ हि पश्चात् तत्र विधेयान्वयः एवञ्च अंगानुवादेन त्रित्वविधौ हृदयाद्यंगानुवादेन त्रित्वविधौ समासे एकदेशस्य अंगशब्दस्य प्रथमो स्वार्थप्रत्यायकत्वं पश्चात् एकदेशान्तरस्य त्रिशब्दस्य इत्यवयवशः व्यापारद्वयप्रसङ्गात् पदद्वयस्यापि सम्भूय व्यापारत्वाभावेन एकार्धीभावलक्षणसामर्थ्याभावात् त्र्यङ्गैरित्यत्र समासो न स्यात् विशिष्टशक्ति अनभ्युपगमे च उद्देश्यविधेयभावेन अन्वयप्रयोजिकायाः पदार्थानां पृथगोपस्थितेः सत्त्वेन प्रथमो भट्टः त्रिभिरङ्गैरित्यादाविव उद्देश्यविधेयभावेन अन्वये बाधकाभावात् तत्सङ्गतरेव एकार्धीभाव अभ्युपगमे तु घटपदात्तु घटत्वयोरिव घटघटत्वयोरिव विशिष्टशक्त्यैव तत्त्वविशिष्टार्थोपस्थित्य न वाक्यार्थरूप उद्देश्यविधेयभावेन अन्वयेति मीमांसकमते तदसङ्गतिः स्पष्टैव विशिष्टशक्तिस्वीकारे एव उद्देश्यविधेयभावेन अन्वयः सोकरयति समासः सिद्ध्यति।